හරිහිවෝ ශ්‍රීමත් භාකවත මූල පාරයින. අද ප්‍රදමස්කන් දහ අද ප්‍රදමෝ ධ්‍යායහා ශෞනකවවාච. जन्माद्यस्य इतरदश्च अर्थेष्वभिन्नस्वराट् तेने ब्रह्महृदायादिकवे मुह्यन्ति यत्सूरयः तेजो वारिमृतां यथा विनिमयो यत्र सर्गो मृषां धाम्ना स्वेन सर्दा निरसकुह्वं सत्यं परं धीमहि धर्मः प्रोजितकैदवोऽत्र परमो निर्मत्सराणां सताम् वेद्यं वास्तवमत्र वस्तु शिवतं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सत्यो हृत्यवृत्यते अत्र कृतिभिः शुश्रूषुभिः तत्शनात् निगमकल्पदरोर्गलितं फलं सुखमुगादमृदत्रवसंहितं विपदभागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः नैमिषे अनिमिषेत्रे ऋषयः शौनकादयः सत्रं स्वर्गाय सहस्र सहस्रसममासत तये कथा मुनयः प्रादर्हुदहुदाग्नयः सत्कृतं सूतमासीनं पप्रचुहो इदमादरात् ऋषय ऊचुः त्वया खलु पुराणानि सेतिहासानि चानक आख्यादानि अप्यधीतानि धर्मशास्त्राणि अन्युत यानि वेदविदां श्रेष्ठो भगवान् बाधरायणः अन्ये च मुनयः सूत परावरविधो सूथ परावरविदुः वेत्तत्सर्वं तत्त्वदः तदनुग्रहात् भ्रूयुः स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्राञ्जसा तत्रा आयुष्मन् भवता यत् विनिश्चितम् पुंसां येखान्ततः श्रेयः तन्नः शंसितुमर्हसि प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनाः मन्दाः सुमन्दमदयो मन्दभाग्या ह्युभद्रुताः भूरिणि भोरिकर्माणि शोधव्यानि विभागशः अधः साधोऽत्रयत्सारं समुद्धृत्य मनीषया ब्रूहिणः श्रद्धधानानां येनात्मा सम्प्रसीदति सूध झाना से बद्रम ते भगवान् सातवदांपदि ही देवक्यां बसु देवस्य जातो यस्य चजीष्या तन्नहा शोशो शमाना नम अरहस्यं घान वर्णितम् यस्यावधारो भूतानाम् शेमायचा भवायचा आपन्नह समस्रदिं घोराम् यन्ना मा विवशो ग्रन्न तदहस्त्यो विमचेत यत् स्वयं भयम् यत्पादसंशयाः सूतमुनयः प्रशमायनाः सद्यः पुनन्त्युपसृष्टाः स्वर्धुन्याभोनुसेवया को वा भगवदस्तस्य पुण्यश्लोकेऽ्यकर्मणः शुद्धिकामो न शृणुयात् यशः कलिमलापहम् तस्य कर्माणि उदाराणि परिगीतानि सूरिभिः ब्रूहि नः श्रद्धदानानां लीलया तदः कलाः अदाख्याहि हरे धीमन् अवदार कदाः शुभाः लीलाविददः स्वैरं ईश्वरस्यात्ममायया वयं तु न वितृभ्यामः उत्तमश्लोकविक्रमे यशृण्वतां रसज्ञानां स्वादु स्वादु पदे पदे कृतवान् किलवीर्यानि सह रामेण केशवः अधिमर्त्यानि भगवान् गूटः कपटमानुषः कलिमागद आज्ञाय क्षेत्रेस्मिन् वैष्णवे भयम् आसीना दीर्घसत्रेण कथायां सक्षणा हरेः त्वं नः सन्दर्शितो धात्रा दुस्तरं निस्थितीर्षतां कलिं सत्त्वहरं पुंसां कर्णधारयिवार्णवं ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां काष्ठामधुनो भेते धर्मः कं शरणं गदः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहिदाय प्रथमस्कन्धे नैमिष्ययो वाक्याने प्रथमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द सद्गुरुमहाराज के जय